બધાના ફોટાને બધાને વિડીયો ઉપર મારા નથી ઉતારતા. ઉભા રહ્યો ઘડીક. ઉભા રહ્યો. આજે મંદિરનો પાટોત્સવ છે એટલે જમણવાર છે અહીંયા સાંજના ભંડારો છે. હા હા રસોઈની બધી તૈયારી થાય છે. સત્યનારાયણની કથા છે. સત્યનારાયણ બાપાની કથા मेघजाय नमो धनियाय नमो सत्यमेघ्यै नमो धनाधनाय नमो तेजोक्षाय नमो सत्यविग्रहाय नमो सर्वविग्रहाय नमो भद्राय नमो निग्रहाय नमो व्यग्रहाय नमो नेत्रंगाय नमो विदाग्रहाय नमो चतुर्मदे नमो चतुर्भावे नमो चतुर्भुजाय नमो चतुर्मदे नमो चतुरात्मने नमो चतुर्भावाय नमो चतुर्वेदे नमो एकमदे नमो समावताय नमो निवृदात्मने नमो चतुराय नमो चतुर्क्रमाय नमो दुर्लभाय नमो दुर्गाय नमो दुरावासाय नमः दुरात्रिणे नमः शुभांगाय नमः लोकसानंगाय नमः संतुष्टे नमः संतुवर्धनाय नमः इंद्रकर्णे नमः महाकर्णे नमः कृतकर्णे नमः कृतात्माय नमः सुंदराय नमः कराय नमः आगदनाय नमः विष्णवे नमः ब्रह्मये नमः शुद्धाय नमः सर्वांगेश्वराय नमः महारदाय नमः महागदाय नमः महाभूताय नमः महानिधये नमः कुमुदाय नमः कुलेशाय नमः पर्जन्याय नमः पावनाय नमः अन्नलाय नमः ભૂદેવો બેઠા ભૂદેવો सर्वदुःखाय नमः पूर्णाय नमः सिद्धाय नमः चतुर्दिने नमः चतुर्दापनाय नमः निगोदराय नमः औदुम्बराय नमः स्वास्थाय नमः चारुणानिशुद्धनाय नमः सहस्रतीर्थे नमः सप्तजीवाय नमः तत्वे नमः सप्तजीवाय नमः अमूर्ते नमः अन्नदाय नमः अर्जिताय नमः वैकृते नमः वैनाशनाय नमः अणवे नमः बृहते नमः अवधूताय नमः सौधूताय नमः गुणकृते नमः निगुणाय नमः और व्यासाय नमः प्रांगस्वाय नमः वंशवर्धनाय नमः अंबारप्रदे नमः कथिताय नमः योगिने नमः योगीशाय नमः सर्वकामदाय नमः आश्रमाय नमः श्रमणाय नमः श्रामाय नमः सुवर्णाय नमः वायुवाहनाय नमः धनुर्धराय नमः धनुर्वेदाय नमः दंडाय नमः दमचित्रे नमः दमाय नमः अपराजिताय नमः सर्वदाय नमः नियमते नमः यमाय नमः सत्यवते नमः स्वस्तिकाय नमः सत्याय नमः सत्य धर्म प्रणाय नमः प्रियाव्याय नमः अहर्याय नमः प्रियुक्ते नमः प्रतिवर्धनाय नमः ध्यानवृत्ते नमः ज्योतिषे नमः सूर्ये नमः बुधबुधे नमः विद्वे नमः सूर्याय नमः सवित्रे नमः कविलोचनाय नमः अनंताय नमः बुधबुधे नमः ओंकारे नमः સત્યનારાયણની કથા છે. આજે અત્યારે 5 કથાઓ છે અને ઓલા રાજુ દાદા આચાર્ય છે અમારે મંદિરના ओम कपिलाय नमः आचार्य अव्याय नमः स्वस्तिदाय नमः स्वस्ति बुधे नमः स्वस्ति नमः स्वस्ति बुधे